अथ द्वादश ज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्यां महाकालं ओङ्कारममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम्, सेतुबन्धे तु रामेशं नागेशं दारुकावने, वारणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे, हिमालये तु केदारं कृष्णेशं शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः, सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ॐ सौराष्ट्रदेशे विशदे तरम्ये ज्योतिर्मयं चन्द्रकलावतंसम्, भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधादिशृङ्गे तुलाद्रितुङ्गे अपि मुदा वसन्तम्, तमर्जुनं मल्लिकापूर्वमेकं नमामि संसारसमुद्रसेतुम्, अवन्तिकायां विहितावतारं मुक्तिप्रदानाय सजाननानाम्, अकालमृत्युपरीक्षणार्थं वन्दे महाकालमहासुरेशम्। कावेरिकानमर्दयो पवित्रे समागमे सजनातारणाय, सदैव मानन्दात् त्रिपुरे वसन्तौमकाश्मीराशं शिवमेकमीडे, पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतम्, सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। याम्ये छन्दगे नगरे अथिरम्य विभूषिताङ्गं विविधश्चैव भोगैः, सद्भक्तिमुक्तिप्रदमीशमेकं श्रीजगन्नाथं शरणं प्रपद्ये। महाद्रिपार्श्वे सचटते रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः, सुरासुरैर्यक्षमहारगाढ्यै केदारमीशं शिवमेकमीडे, सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे, यद्वसनात् पातकमासुनाशं प्रयातितं त्र्यम्बकमिषमीडे, सुताम्रपणिर्जलराशियोगे निबध्यसेतुं विशिखैरशकक्षैः, श्रीरामचन्द्रेण समर्पितं तं रामेश्वराक्षं नियतं नमामि। यं डाकिनी शाकिनीका समाजे निषेव्यमाणं पिशितासनैश्च, सदैव भीमादिपदप्रसिद्धं तं शकरं भक्तहितं नमामि। सानन्दमानन्दवने वसन्तमानन्दकन्दं हतपापवृन्दम्, वाराणासीनाथमनानराथं विश्वनाथं शरणं प्रपद्ये। इलापुरे रम्यविशालकेऽस्मिन् समूल्लशतं च जगद्वरेण्यं, वन्दे महोदारतस्वभावं कृष्णेश्वराक्षं शरणं प्रपद्ये। ज्योतिर्मयद्वादशालिङ्गकानां शिवात्मानं प्रोक्तमिदं क्रमेण, स्तोत्रं पठित्वा मनुजो अतिभक्त्या फलम्, तदालोक्य निजं भजे च। इति श्रीमत्शङ्कराचार्यविरचितं द्वादश ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णम्।